नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतं। मङ्गलेन आरम्भः। अस्माकं पठनं पञ्चतन्त्रम् इति। ॐ ब्रह्मा रुद्रकुमारः हरिवरुणयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यौ सरस्वती उदधियुगनगाः वायुर्विभुजङ्गाः सिद्धा नद्योऽश्विनौ श्रीः दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः पान्तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्म इदं तन्त्रैः पञ्चभिः एतत् चकार सुमनोहरं शास्त्रम्। अनुवर्तयामः अस्माकं पठनं। मन्ये गतवर्गे वयम् अत्र दृष्टवन्तः किं चन्दनैः सकर्पूरैः तुहिनैः किञ्च शीतलैः सर्वे ते मित्रगात्रस्य कलां नार्हन्ति षोडशीं तथा च केन अमृतमिदं सृष्टं मित्रमिति अक्षरद्वयम् आपदां च परित्राणां शोकसन्तापभेषजम्। यदा आपदः भवन्ति तदा मित्राणामेव सहायं भवति। पुनः वयं तरामः। मित्रैः विना वयं कथं तारयामः इति कष्टानि इति पूर्वमासीत्। पुनः तत्रैव कथं विश्वासं करोमि, केषां मित्राणां विश्वासं करोमि, केषां न क्रियते इति, विश्वासः न क्रियते इति अपि आसीत् अस्माकं पठनम्। इदानीम् अग्रे यदा तत् श्रुत्वा इदानीं किम् अभवत्, लघुपतनकः तव मित्रमहं लघुपतनकः नाम वायसः चिरात् सोत्कण्ठः समायातः इति उक्तं किल तेन लघुपतनकेन। इत्युक्ते सोत्कण्ठः इत्युक्ते अतीव द्रष्टुकामः, अतीव तस्य मित्रं द्रष्टुकामः इति आसीत् तत्र। तत् तदर्थम् इदानीं बहुकालात् आगतवान्, बहुकालात् दिदृक्षुः, द्रष्टुकामः, द्रष्टुमिच्छामि मम स्नेहितं मन्तरकम् इति वदति लघुपतनकः। तस्मात् भवान् आगत्य आलिङ्गय माम् इति वदति लघुपतनकः। उक्तं च किमुक्तं, किं चन्दनैः सकर्पूरैः तुहिनैः किञ्च शीतलैः सर्वे ते मित्रगात्रस्य कलां नार्हन्ति षोडशीम् इति अस्ति। तदपि वयं दृष्टवन्तः। एवं वदति लघुपतनकः। मित्रस्य महत्त्वम् इति वैशिष्ट्यमपि वदति एषः लघुपतनकः। तद् सर्वं श्रुत्वा एषः कूर्मः मन्तरकः इति कूर्मः पूर्वं किं चिन्तितवान्, एषः कः लघुपतनकः, तस्य उपरि मूषकः भवति, एतत् किञ्चित् वियर्ड् भवति, एतत् तथा लोके तथा न दृश्यते इति जलस्य अन्ते गच्छति किल, भवन्तः जानन्ति पूर्वम् एतत्। इदानीं निपुणतरं परिज्ञाय इति पदमस्ति तत्र। तत्र किमस्ति भाष्यमध्ये अपि पश्यन्तु। निपुणतरम् इत्युक्ते सम्यक् रूपेण पुनः परिशीलयति, परिशील्य किं सत्वरं सलिलात् बहिरागच्छति। सलिलात् इत्युक्ते जलात् निष्क्रम्य बहिरागत्य पुलकिततनुः आनन्द अश्रुपूरितनयनः भवति। किं भवति, प्रियः प्रिया वा यदा आगच्छति तदा किं भवति, तनुः शरीरं पुलकितशरीरं भवति किल। किमर्थं चेत् तनुः आनन्द अश्रुपूरितनयनः अपि दृश्यते तस्य। यदा मित्रस्य दर्शनं भवति अथवा श्रवणं भवति तथा मन्तरकः प्रोवाच। अत्र पश्यन्तु भाष्यमध्ये अपि पुलकिततनुः इत्युक्ते
रोमाञ्चितशरीरः तत् ये किं वदति एहि एहि आगच्छ आगच्छ इति सः वदति वीर्यम् अत्र वीर्यम् इति पदस्य अस्ति तत् श्रुत्वा पुलकिततनुरानन्दाश्रुपूरितनयनः मन्तरकः प्रोवाच एहि एहि मित्र आलिङ्गय मां चिरकालात् मया त्वं न सम्यक् परिज्ञातः बहुकालम् अभवत् अतः सम्यक् न अभिज्ञातः त्वम् इति वदति न परिज्ञातः तेन अहं सलिलान्तः प्रविष्टः पूर्वम् इदानीं सम्यक् परिज्ञाय निपुणतरं परिज्ञाय इत्युक्ते सम्यक् परिज्ञाय इदानीं बहिरागतवान् इति मन्तरकः निवेदयति मित्र मित्राय पुनः वदति उक्तं च इदानीं मन्त्रकः उवाच उक्तं च यस्य ज्ञायते वीर्यं न कुलं न विचेष्टितं न तेन संगतिं कुर्यात् इति उवाच बृहस्पतिः अतः अहं न बहिर्नागतवान् पूर्वम् इत्युक्ते यस्य स्पष्टं न भवति कुलं वा वीर्यं वा विचेष्टितं वा किं किं कर्तुम् इच्छति एषः जन्तुः वा सत्त्वं वा इति न ज्ञायते पूर्वम् अतः बृहस्पतिः किं वदति तत्र सङ्गतिम् इत्युक्ते मेलनं न कुर्यात् तेन इति उक्तम् अतः अहं पूर्वं न बहिरागतवान् इति सः निवेदयति भाष्यमध्ये अपि पश्यन्तु भवन्तः अं, यस्य अ, अ, यस्य वीर्यम् इत्युक्ते पराक्रमः विचेष्टितम् इत्युक्ते व्यापारादि इति तत्रापि अस्ति भाष्यमध्ये चिरकालात् इत्युक्ते चिरवियोगात् हेतोः तस्मात् हेतोः अहं न दृष्टवान् अथवा न परिज्ञातः त्वम् इति अस्तु अग्रे गच्छामः एतावत् वयं पठितवन्तः गतवर्गे इदानीम् अनुवर्तयामः इतः एवमुक्ते लघुपतनकः वृक्षात् अवतीर्य लघुपतनकः अपि अ, श्रुत्वा मन्तरकस्य वचनं श्रुत्वा तस्मिन् समये एवमुक्ते लघुपतनकः वृक्षात् अवतीर्य तं मन्तरकं पूर्वम् आलिङ्गितवान् अथवा साधु इदमुच्यते किं साधु इदमुच्यते इत्युक्ते अमृतस्य प्रवाहैः किम् अमृतस्य प्रवाहैः किं कायक्षालनसम्भवैः चिरात् मित्रपरिष्वङ्गः योऽसौ मूल्यविवर्जितः इति अ, सुभाषितम् इदानीं अ, कायक्षालनसम्भवैः इदानीं नदी नदीमध्ये वा कुत्रचित् स्नानं कर्तुं वयं गच्छामः चेत् काय इत्युक्ते शरीर क्षालन स्नानं शरीरक्षालन सम्भवैः जलैः जलप्रवाहः भवति किल तदा अथवा शवर् मध्ये अपि यत्र कुत्रापि जलप्रवाहः यत्र भवति तत्र जलप्रवाहैः तत् जलप्रवाहाः किं कुर्वन्ति काय शरीरक्षालनसम्भवाः भवन्ति तत् अतः जलप्रवाहैः अत्र पश्यन्तु भवन्तः कायक्षालनसम्भवैः इत्युक्ते देहक्षालनयोग्यैः जलैः अ, तत् मित्रपरिष्वङ्गः मित्रस्य आलिङ्गनं वर्जितः इत्युक्ते अमूल्यः मूल्यरहितश्च इति अत्रापि अस्ति इत्युक्ते यदा अमृतस्य प्रवाहाः इत्युक्ते जलस्य प्रवाहाः भवन्ति कथं भवति चेत् कायक्षालनसम्भवैः भवन्ति इत्युक्ते जलबिन्दवः प्रवाहरूपेण अस्माकं स्नानसमये कायक्षालनसम्भवैः अपि यथा कुर्वन्ति शरीरं शरीरस्य उपरि तत् अमृततुल्यम् आनन्द यथा भवति अस्माकं शरीरे तदपि तेन अपि तुल्यं नास्ति मित्रस्य आलिङ्गनम् इति वदति श्लोके इत्युक्ते
बहुकालात् यदा मित्रम् आगच्छति चेत्, प्रियः वा प्रिया वा बहुकालात् आगच्छति चेत् तस्य वा तस्याः वा परिष्वङ्गः, परिष्वङ्गः इत्युक्ते आलिङ्गनं, तस्य अनुभवः कथं भवति चेत् मूल्यविवर्जितः भवति, इत्युक्ते अमूल्यं भवति। अमृतस्यापि इतोपि अधिकं तुल्यम्, इत्युक्ते तत्र शरीरक्षालनसम्भवैः जलैः प्रवाहैः अमृतस्य तत्रापि तत्रापि किम् इति वदति। तदपि तावत् सुखं न जनयति इति अर्थः अस्ति। परन्तु आलिङ्गनं तु, परिष्वङ्गः तु मूल्यविवर्जितः, इत्युक्ते अमूल्यः, तत्र मूल्यमेव नास्ति, वक्तुमेव न शक्नुमः इति अर्थः अस्ति। मूल्यरहितः, मूल्यविवर्जितः इत्युक्ते अमूल्यः इति अत्र भाष्यमध्ये अपि दत्तमस्ति। अस्तु, अग्रे गच्छामः वयम्। एवं द्वौ अपि तौ विहितालिङ्गनौ परस्परं पुलकितशरीरौ वृक्षात् अधः समुपविष्टौ, उपविष्टौ, एवम् उपविष्टौ प्रोचतुः इत्युक्ते परस्परं वार्तालापं कुर्वन्ति। आत्मचरितवृत्तान्तम्, मित्रद्वयं यदा मिलितः, मित्रद्वयं यदा आगच्छति तदा किं भवति? आत्मचरितवृत्तान्तं परस्परं श्रोतुकामः भवन्ति। श्रोतुकामौ भवतः एतौ इदानीं सम्यक् वृक्षात् अधः समुपविष्टौ प्रोचतुः आत्मचरितवृत्तान्तम्। इदानीं पार्श्वे कः भवति भवन्तः जानन्ति किल? हिरण्यकः अपि मन्तरकस्य प्रणामं कृत्वा, इत्युक्ते आदरेण प्रणामं कृत्वा वायस अभ्यासे समुपविष्टः। वायस इत्युक्ते लघुपतनकस्य, अभ्यासे इत्युक्ते समीपे, समुपविष्टः, तत्र एव हिरण्यकः अपि समुपविष्टः। अथ तं समालोक्य, इत्युक्ते हिरण्यकं समालोक्य मन्तरकः लघुपतनकं किं वदति? मन्तरकः लघुपतनकम् आह, भोः कोऽयं मूषकः इति वदति। अति सरलं संस्कृतमस्ति अत्र। अयं मूषकः कः, एषः कः इति पृच्छति। भोः, लघुपतनकम् उद्दिश्य वदति, कस्मात् त्वया, किमर्थं, कस्मात् इत्युक्ते किं कारणं, कस्मात् त्वया भक्ष्यभूतः अपि पृष्ठमारोप्य आनीतः? एषः मूषकः भक्ष्यभूतः इत्युक्ते आहारविषयः, तथापि तं पृष्ठमारोप्य अत्र आनीतः भवता। कथमेतत्, कस्मात् कारणात्, किं कारणम् अत्र इति सर्वं वदतु इति इदानीं मित्रं वदति। पुनः वदति, तत् न अत्र स्वल्पकारणेन भाव्यम्। अत्र किमपि स्वल्पकारणं न भवति। एतादृशम् आश्चर्यमस्ति, यत्र आश्चर्यमस्ति तत्र स्वल्पकारणं किमपि न भाव्यं, तत्र न मन्तव्यं किल इति लघुपतनकः वदति। तत् श्रुत्वा लघुपतनकाः, भोः हिरण्यको नाम मूषकः अयम्। पश्यतु, परिचयकारणं, परिचयं कथं वयं कुर्मः इति अपि अत्र अस्ति। भोः हिरण्यकः, हिरण्यकः नाम मूषकः अयम्, इत्युक्ते एषः हिरण्यकः नाम मूषकः मम सुहृद्, द्वितीयमिव जीवितम्। इत्युक्ते ई मित्रस्य लक्षणं कथं भवति चेत्, सुहृत् मित्रं, तस्य परिचयं कथं भवति चेत्, मम एव जीविततुल्यं, मम एव जीवनतुल्यं, द्वितीयमिव जीवितमिव इति वदति। तत् किं बहुना, किं बहु वक्तुमिच्छामि? पर्जन्यस्य यथा धाराः, पर्जन्यस्य यथा धाराः, यथा च दिवि तारकाः सिकतारेण, सिकतारेणवः, सिकतारेणवः, यद्वत्
संख्यया परिवर्जिताः गुणाः संख्या परित्यक्ताः तद्वद् अस्य महात्मनः परं निर्वेदमापन्नः सम्प्राप्तः अयं तवान्तिकम् इति वदति। तस्य अर्थं प्रतिपदार्थं वयं दृष्ट्वा पुनः एतत् श्लोकद्वयं वयं वदामः। अहं वदामि, भवन्तः अनुवदन्तु किञ्चित् अनन्तरम्। इदानीं वर्षस्य मेघेभ्यः वर्षं पतति किल भूमौ, तदानीं वर्षधाराः तत्र जलबिन्दवः वयं पश्यामः किल वर्षे। पर्जन्यस्य धाराः इत्युक्ते जलबिन्दुधाराः आकाशात् भूमौ यदा पतन्ति, तद्धाराः जलबिन्दवः धाररूपेण पतन्ति, तदा कति धाराः भवन्ति, कति जलबिन्दवः भवन्ति इति वयं सङ्ख्यातुं शक्नुमः वा? वदन्तु भवन्तः, शक्नुमः वा वयं? न महोदय। न महोदय, न किल। तथैव दिवि नक्षत्राणि तारकाः कति इति वयं सङ्ख्यातुं शक्नुमः वा इति प्रश्नः अस्ति अत्र। पुनः सिकतारेणुः, सिकता इत्युक्ते भवन्तः समुद्रसमीपे सिकता भवन्ति किल, बहु तस्य सिकतासु एव पादक्षेपणं कृत्वा जनाः सञ्चरन्ति किल। सिकताः, भवन्तः जानन्ति सिकताः समुद्रतटे भवन्ति। भवननिर्माणे अपि सिकताः उपयोगं कुर्वन्ति किल। तत्र सिकता रेणुः भवति, सिकता रेणवः भवन्ति किल। सिकता रेणवः समुद्रसमीपे यदा वयं पादौ क्षिप्त्वा गच्छामः, तदा रेणूनां सङ्ख्यातुं प्रभवामः वा वयं? न किल। तद्वत् यद्वत् संख्यया परिवर्जिताः, यथा संख्यातुं वयं न शक्नुमः इत्युक्ते संख्यया परिवर्जिताः इत्युक्ते संख्यया कियत् कियान् इति वयं वक्तुं न शक्नुमः, इत्युक्ते अमूल्यं तत्। संख्यया परिवर्जिताः इत्युक्ते पुनः अतीव अमूल्यम्, अतीव इत्येव अत्र वर्तते। तद्वत् गुणाः, एतस्य हिरण्यकस्य गुणाः अपि संख्या परित्यक्ताः। बहु बहु सुन्दरमस्ति एतत् श्लोकम्। इत्युक्ते यथा यथा प्रशंसा भवति, गुणानां प्रशंसा, एतस्य ज्ञानं वा गुणाः वा हिरण्यकस्य कति उत्तमगुणाः सन्ति इत्यस्य कथमस्ति श्लोकं पश्यन्। संख्या परित्यक्ताः गुणाः तद्वत्, तद्वत् इत्युक्ते यद्वत् पर्जन्यस्य धाराः, यद्वत् दिवि इत्युक्ते आकाशे तारकाः रात्रौ सिकता रेणवः संख्यया परिवर्जिताः भवन्ति, तद्वत् अस्य महात्मनः हिरण्यकस्य गुणाः संख्या परित्यक्ताः इत्युक्ते अमूल्याः, अनेके इति अर्थः। अनेके उत्तमगुणाः, उत्तमगुणयुक्तः एषः हिरण्यकः। परन्तु निर्वेदम् आपन्नः इत्युक्ते किञ्चित् दुःखम् अनुभवन् अस्ति इदानीं। निर्वेदम् आपन्नः सम्प्राप्तः अयम् तवान्तिकं, तव समीपम्, अन्तिकं नाम समीपं, तव समीपं सम्प्राप्तः अयम्, अयं हिरण्यकः सम्प्राप्तः। एतत् श्लोकम् उत्तमम् अस्ति इति कारणात्, इत्युक्ते कवेः वर्णनं बहु, विष्णुशर्मणः वर्णनं बहु सम्यक् अस्ति कारणात् वयमपि, अहं वक्ष्यामि, भवन्तः कृपया अनुवदन्तु। पर्जन्यस्य यथा धाराः, पर्जन्यस्य पर्जन्यस्य यथा धाराः धाराः यथा च दिवि तारकाः, यथा च दिवि तारकाः सिकता रेणवः यद्वत् सिकतारेणवः यद्वत् संख्यया परिवर्जिताः संख्यया परिवर्जिताः गुणाः संख्या परित्यक्ताः
गुणाः संख्या परितक्ताः परितक्ताः तद्वत् अस्य महात्मनः तद्वत् अस्य तस्य महात्मनः महात्मनः परं निर्वेदमापन्नः परं निर्वेदमापन्नः निर्वेदमापन्नः सम्प्राप्तोऽयं तवान्तिकम् प्राप्तोऽयं सम्प्राप्तवान्तिकम् तवान्तिकम् पूर्वस्य श्लोकस्य अपि उच्चारणं कुर्मः। एतदपि बहु सम्यक् अस्ति। अमृतस्य प्रवाहैः किम् अमृतस्य अमृतस्य प्रवाहैः प्रवाहैः किम् किम् कायक्षालनसम्भवैः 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 चिरात् मित्रपरिष्वङ्गः चिरात् मित्रपरिष्वङ्गः मित्रपरिश्रमः योऽसौ मूल्यविवर्जितः योऽसौ योऽसौ मूल्यविवर्जितः मूल्यविवर्जितः। अग्रे गच्छामः। मन्तरकः एतत् श्रुत्वा मन्तरकः किमस्य वैराग्यकारणम् इत्युक्ते निर्वेदमापन्नः वैराग्यं पूर्वमपि उक्तं किल हिरण्यकेन, परन्तु वायसः पृच्छति पूर्वं किं कारणम् इत्युक्ते अनन्तरं वक्ष्यामि इति वदति किल। प्रथमं गच्छामः तत्र, अनन्तरं वक्ष्यामि इति भवन्तः स्मरन्ति किल पूर्वं। वायसः बहु सरलं संस्कृतम् अस्ति। मन्तरकाः किमस्य वैराग्यकारणम् अस्य इत्युक्ते हिरण्यकस्य वैराग्यकारणं किम्। वायसः लघुपतनकाः पृष्टः मया, पूर्वमेव एतत् पृष्टः मया, परम् अनेन अभिहितम्, अभिहितम् इत्युक्ते उक्तम्, परन्तु अनेन इत्युक्ते हिरण्यकेन, अभिहितम् इत्युक्ते हिरण्यकेन उक्तं। किम् उक्तं? यत् बहु वक्तव्यम् अस्ति इति। किं कारणं वैराग्यं, किमर्थं भवान् किञ्चित् शोकसन्तप्तः एवम् अस्ति भवान् इत्युक्ते बहु वक्तव्यम् अस्ति इति वदति। तत्र गत्वा वक्ष्यामि इति वदति। तत् तत्रैव गतः कथयिष्यामि इति पूर्वमुक्तं किल। तत् तत् कारणं, तत् बहु वक्तव्यं यदस्ति तत् तत्रैव गतः कथयिष्यामि। ममापि न निवेदितम् एतावत् पर्यन्तम् इति लघुपतनकः वदति। कस्मै? एतस्मै मन्तरकाय निवेदय। तद् भद्र हिरण्यक इत्युक्ते हे हितचिन्तक, भद्र इत्युक्ते मङ्गलचिन्तक हिरण्यक इदानीं निवेद्यताम् इति वदति। तद् हे हिरण्यक इदानीं निवेद्यताम्। उभयोः अपि इत्युक्ते उभयोः इत्युक्ते कयोः उभयोः? लघुपतनक मन्तरकयोः उभयोः अपि आवयोः निवेद्यताम् उभयोः अपि आवयोः आवयोः आम्, आवयोः हस्तत् आवयोः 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 मुद्रणम् आत्मन आत्मनः वैराग्यकारणं तत् तत् आत्मनः वैराग्यकारणं तत् आत्मनः वैराग्यकारणम् इति इत्रापि पश्यन्तु भवन्तः। तत् आत्मनः वैराग्यकारणम् इदानीं वदतु इति अत्रापि पश्यामः। इदानीं निवेद्यताम् उभयोः अपि आवयोः, उभयोः अपि आवयोः तद् आत्मनः वैराग्यकारणम्। किञ्चित् मुद्रदोषणमस्ति पूर्वस्मिन् पुस्तके, अत्र सम्यक् अस्ति। उभयोः अपि आवयोः तत् आत्मनः वैराग्यकारणम् इदानीं निवेदिताम्। एतावत् स्पष्टमस्ति किल। तर्हि सो अब्रवीत्, हिरण्यक अब्रवीत्। इदानीं कथा आरभ्यते। अत्र बहु सम्यक् अस्ति। हिरण्यकस्य वचनं अत्र बहु कथारूपेण सम्यक् अस्ति। अतः एव अनन्तरं वक्ष्यामि इति इदानीम् अत्र भवति। इदानीं कथा आरभ्यते। इदानीं हिरण्यकस्य वचनात् आरभ्यते। इदानीम् अस्ति
दक्षिणात्ये जनपदे महिलारोप्यं नाम नगरम्। कुत्र अस्ति महिलारोप्यं नाम नगरं कुत्र अस्ति? दक्षिणात्ये, दक्षिणप्रदेशे जनपदे, तस्मिन् राज्ये, तस्य नातिदूरे मठायतनं भवति। कस्य? श्रीमहादेवस्य, इत्युक्ते शिवस्य आलयं भवति, शिवालयः भवति। मठायतनम्, आयतनं भगवतः श्रीमहादेवस्य। तत्र मठमपि अस्ति, देवालयः अपि अस्ति, पार्श्वे मठः अपि अस्ति, यत्र स्वामिनः निवासं कुर्वन्ति, अतिथीनां सत्कारं कुर्वन्ति। तादृश मठायतनं भवति तत्र। देवस्य आलयः अपि अत्र, मन्दिरमपि अस्ति अत्र। नातिदूरे मठायतनं भगवतः श्रीमहादेवस्य। तत्र च ताम्रचूडः नाम परिव्राजकः प्रतिवसति स्म। ताम्रचूडः इति तस्य नाम। परिव्राजकः इत्युक्ते स्वामी, परिव्राजकः प्रतिवसति स्म। स च नगरे किं करोति? भिक्षाटनं कृत्वा। ते पंडिताः एव, परन्तु त्यागिनः, त्यागबुद्धिः, स्वार्थबुद्धिः न भवति किल तेषां सर्वदा। अथ एव भिक्षाटनं कुर्वन्ति, इत्युक्ते न किञ्चित् अपि परिग्रहणं न भवन्ति तेषां परिव्रजकानां। तेनैव भगवत् भक्तिः इत्यादि भवन्ति तेषां। स च नगरे, सः इत्युक्ते कः? ताम्रचूडः। ताम्रचूडः कः? परिव्राजकः। भिक्षाटनं कृत्वा प्राणयात्रां समाचरतु। भिक्षाशेषं च तत्रैव भिक्षापात्रे, इत्युक्ते यत् यत् भिक्षां कृत्वा यत् यत् लभते तत् भिक्षापात्रे निधाय संस्थाप्य, तद् भिक्षापात्रं नागदन्ते अवलम्ब्य पश्चात् रात्रौ स्वपिति। नागदन्ते इत्युक्ते इदानीं मञ्चस्य कोणे अथवा कोष्टके हुक् भवति। हुक् कथं भवति? यदा गजस्य दन्तः भवति किल, तथैव हुक् अस्माकं इदानीं कदाचित् अस्माकं प्रोञ्छः अपि, टवल्स् अपि, वस्त्राणि अपि वयं वि पुट् आन् द हुक्स्, रैट्? सेम् थिङ्ग्, नागदन्तः इत्युक्ते a hook like that, like big hook like that, where things are अवलम्बन्ते, वस्तूनि अवलम्बन्ते, तत्र स्यूतः वा वस्त्राणि वा। एतत् अत्र पात्रं, भिक्षापात्रं स्यूतमध्ये संस्थाप्य तत्र अवलम्बयति एषः। तत्र अवलम्ब्य नागदन्ते पश्चात्, तत्पश्चात् रात्रौ स्वपिति, एवं शयनं करोति रात्रौ। प्रत्यूषे किं करोति? प्रभाते, प्रत्यूषे इत्युक्ते प्रभाते किं करोति सः? तत् अन्नं, यत् अन्नं भोजनं तस्मिन् पात्रे भवति, कर्मकराणां दत्त्वा। कर्मकराः इत्युक्ते एम्प्लायीस्, तत्र ये मन्दिरे कार्यं कुर्वन्ति प्रातःकाले आगत्य, कर्मकराणां दत्त्वा सम्यक् तत्रैव देवतायतने, देवता आयतनम् इत्युक्ते मन्दिरं, देवतायतने सम्मार्जन उपलेपन मण्डनादिकं कार्यं भवति किल, इत्युक्ते शुद्धीकरणकार्यं भवति किल। न केवलं भूमौ, भित्तीनामपि, भूमिप्रदेशेषु अपि सम्मार्जनं भवति। सम्मार्जनानन्तरम् उपलेपनं भवति। उपलेपनम् इत्युक्ते तत् सम्यक् तत् भवति किल, मुग्गु इति वदन्ति ते, तत् विविधवर्णेषु एवं कुर्वन्ति, अलङ्कारं कुर्वन्ति। मण्डनम् इत्युक्ते अलङ्कारम्। उपलेनेन मण्डनं भवति, सम्मार्जन अनन्तरम् अलङ्कारमपि भवति। मन्दिरस्य स्वच्छता भवति, शुभ्रता भवति, अलङ्कारं भवति, यत्र आनन्दं जनयति भक्तानां। तादृशकार्यं कर्तुं तत्र कर्मकराः भवन्ति।
तेषां भोजनसमर्पणाय एतत् पात्रं तत्र आनयति, एषः ताम्रचूडः। एवं कथा अस्ति। परन्तु संस्कृतं पश्यन्तु, अत्र सरलमस्ति। किं चेत् देवतायतने सम्मार्जनम्, उपलेपनं, मण्डनम् इत्यादिकम्, एतत् सर्वम् अस्माकं जीवने अपि उपयोगं वयं कर्तुं शक्नुमः पदानाम् एतेषाम्। इदानीं समाज्ञापयति। अ, आज्ञापयति इत्युक्ते किम् आज्ञापयति? कार्याणि। कीदृशकार्याणि? सम्मार्जन, उपलेपन, मण्डनादिककार्याणि समाज्ञापयति। अन्यस्मिन् दिने, अन्यस्मिन् अहनि मम बान्धवैः निर्वेदितं। मम बान्धवैः निर्वेदितम् इत्युक्ते हिरण्यकस्य। इदानीं हिरण्यकः वदति एतत् सर्वं। बान्धवैः निवेदितं किं? स्वामिन् मठायतने सिद्धम् अन्नं मूषकभयात् तत्रैव भिक्षापात्रे निहितं नागदन्ते अवलम्बितं तिष्ठति सदैव। तत्र सदैव नागदन्ते अवलम्बितं भिक्षापात्रे सिद्धम् अन्नं मूषकभयात् कः स्थापयति तत्र? ताम्रचूडः स्थापयति। ताम्रचूडः कः? परिव्राजकः। किमर्थं तत्र स्थापयति? मूषकभयात् स्थापयति। तद् तस्मात् कारणात् तद् वयं भक्षयितुं न शक्नुमः। अवगच्छन्ति इदानीं? मूषकबान्धवाः हिरण्यकसमीपे आगत्य मम बान्धवैः निवेदितं किं तत्? वयं तत् भोजनं भक्षयितुं न शक्नुमः। स्वामिनः इत्युक्ते हे स्वामी, हे हिरण्यक, हिरण्यकस्य पुनः अगम्यं किमपि नास्ति। स्वामी प्रशंसं कुर्वन्ति ते सर्वे बान्धवाः। स्वामिनः पुनः अगम्यं किमपि अस्ति इत्युक्ते यत्र कुत्रापि ते स्थापयन्तु भोजनं। एवं कूर्दति। हिरण्यकस्य शक्तिः, बहुशक्तिः अस्ति हिरण्यकस्य। एवं ते सर्वे बान्धवाः जानन्ति हिरण्यकस्य किमपि असाध्यं नास्ति इति ते जानन्ति। अतः ते वदन्ति स्वामिनः इत्युक्ते हिरण्यकस्य पुनः किमपि अगम्यं, किमपि असाध्यम् अस्ति वा? नास्ति, किमपि नास्ति। तत् किं वृथा अटनेन अन्यत्र अन्यत्र भोजन अन्वेषणे अन्यत्र अटनेन किमर्थम्? अत्र सिद्धमस्ति भोजनम्। अद्य तत्र गत्वा यथेष्टं भुञ्जामहे तव प्रसादात्। स्पष्टमस्ति किल एतावत् पर्यन्तं? तत्र गत्वा यथेच्छं भुञ्जामहे तव प्रसादात् इत्युक्ते तव शक्तिसामर्थ्यकारणात्, तव प्रसादात् वयं तत्र गच्छामः इति बान्धवः हिरण्यकं वदन्ति तस्मिन् मठायातनसमीपे। तद् आकर्ण्य, तत् श्रुत्वा अहम् इत्युक्ते हिरण्यकः, इदानीं हिरण्यकः वदति किल, अहं सकल यूथ परिवृतः। यूथ इत्युक्ते समूह, गैङ्ग् इति। सकल यूथ परिवृतः इत्युक्ते परिवृतः, तैः परिवृतः अहं तत्क्षणात् एव इत्युक्ते इम्मीडियेट्लि, देन् एण्ड् देर्, तत्क्षणात् एव तत्र गतः। सकल यूथ इत्युक्ते सकल जनैः बान्धवैः सह परिवृतः तत्क्षणात् एव तत्र गतः, यत्र भोजनम्। उत्पत्य च तस्मिन् भिक्षापात्रे समारूढः। आरूढवान् अहम् इत्युक्ते तस्य सामर्थ्यं तथा भवति। अन्यैः यत् न क्रियते हिरण्यकस्य तत् भवति। उत्पतनं भवति तस्य। उत्पतति इत्युक्ते उत्कूर्दति इति। उत्पत्य च
तस्मिन् भिक्षापात्रे समारूढः तत्र भक्ष्यविशेषाणि सेवकानां दत्वा पश्चात् स्वयमेव भक्षयामि। तत्र किं करोति हिरण्यकः? भक्ष्यविशेषाणि प्रथमं सेवकानां ददाति हिरण्यकः। तदनन्तरं तद्दत्त्वा पश्चात् स्वयमेव भक्षयामि। एतत् सर्वं नायकस्य लक्षणमस्ति। प्रथमम् अस्माकं जनानां टेक् केर् आफ् युवर् टीम् मेम्बर्स् फस्ट् इति नायकस्य तत् क्वालिटी अस्ति। सर्वेषां तृप्तिः यदा यदा जाता, सर्वेषां तृप्तौ जातायां भूयः स्वगृहं गच्छामि। सम्यक् अस्ति? इत्युक्ते तृप्तौ जातायाम् इत्युक्ते सम्यक् खादित्वा इति। भूयः स्वगृहं गच्छामि। एवं नित्यमेव तदन्नं भक्षयामि इति मूषकस्य कथनं, हिरण्यकस्य कथनं। परिव्राजकः अपि इत्युक्ते ताम्रचूडः अपि यथाशक्ति रक्षति। सः अपि भोजनं रक्षयितुं यथाशक्ति प्रयत्नं करोति किल। परं यदा एव निद्रान्तरितः भवति सः, पश्यतु सरलं संस्कृतं कथमस्ति भवतु, यदा एव निद्रान्तरितः भवति एषः, तदा अहं तत्र आरुह्य आत्मकृत्यं करोमि। इत्युक्ते यथेष्टं स्वस्य कार्यं करोमि। आत्मकृत्यम् इत्युक्ते स्वस्य कार्यं। किं तत् स्वस्य कार्यं? तत्र उत्पत्य एवं नित्यमेव तदन्नं भक्षयितुं तत्सर्वम् आत्मकृत्यं। तथा अहं करोमि। स्पष्टमस्ति इदानीम्? इत्युक्ते एकतः प्रव्राजकः यथाशक्ति रक्षयितुं प्रयत्नं करोति, अपरत्र मूषकः यथाशक्ति भक्षयितुं प्रयत्नं करोति। एषः यथाशक्ति रक्षयितुं प्रयत्नं करोति, अत्र भक्षयितुं प्रयत्नं भवति। एवमेव वैशिष्ट्यमस्ति विष्णुशर्मः। विरुद्धं द्वयं स्थापयति कथासु। विष्णुशर्मा बहु सम्यक् रचयति एषः ग्रन्थकर्ता। अथ कदाचित् तेन मम रक्षणार्थं महान् प्रयत्नः कृतः। तेन इत्युक्ते केन? ताम्रचूडेन, परिव्राजकेन मम इत्युक्ते मत्तः मम रक्षणार्थं महान् यत्नः कृतः। किं करोति? प्रयत्नं करोति। ताम्रचूडः कथं मूषकात् भोजनम् एतत् रक्षणं करोमि इति अतीव प्रयत्नं करोति। तदानीं किं करोति? जर्जरवंशः समानीतः। वंशः इत्युक्ते भवन्तः जानन्ति किल। वंशी इति अपि तत् फ्लूट् भवति। फ्लूट् इत्युक्ते वंशी। फ्लूट् कथं भवति? दण्डेन स्पेशल् दण्डः भवति। वंश इत्युक्ते स्पेशल् दण्डः। जर्जर इत्युक्ते टु हिट् दट् ताडनं। जर्जरवंश तत् दण्डेन यथा दण्डनं करोति दण्डेन, तादृश जर्जरवंशम् आनयति सः। किमर्थं चेत् हिरण्यकं दण्डयितुं। कथं मूषकस्य निवारणं किमपि आवश्यकम्। एवमेव न गच्छति मूषक इति जर्जरवंशः समानीतः तेन ताम्रचूडेन। इत्युक्ते जर्जरवंशम् आनयति सः। अत्रापि पश्यन्तु, भाष्यं मध्ये पश्यन्तु भवन्तः। अत्र पश्यन्तु, अत्रापि अस्ति कर्मकराणाम् इत्युक्ते भृत्यानां आज्ञापयति तत्सर्वं कर्तुम् इत्यस्ति। पुनः अत्र पश्यन्तु,
सिद्धम् अन्नम् इत्युक्ते पक्वान्नम्, अगम्यम् इत्युक्ते गन्तुम् अशक्यम्, अटनेन भ्रमणेन इत्यपि अस्ति। पुनः प्रासादात् एवं प्रसादात् इत्युक्ते कृपा विशेषात्, यूतपरिवृतः समूह अन्वितः, उत्पत्य निद्रान्तरितः इत्युक्ते निद्रान्तर्गतः, आत्मकृत्यम् इत्युक्ते स्वकृत्यं भक्षणम् इति अर्थः। तदपि वयं दृष्टवन्तः। अत्र पश्यन्तु, त्रासार्थं भयोत्पादनार्थं यत्नः प्रयत्नः जर्जरवंशः इत्युक्ते एतदेव दर्शयितुम् अहम् अत्र पुस्तकम् एतत् स्थापयामि। विस्फारित मध्यभागः वंशः इति अस्ति। इत्युक्ते यत्र अस्माकमपि मार्जनार्थमपि वयं कुर्मः किल, विस्फारित मध्यभागः वंशः अपि वयं इत्युक्ते दण्डनार्थं विस्फारितम् इत्युक्ते one one what happens is you will have a dandanam vamsham, then it will be cut longitudinally into 2 or 3 pieces. I don't know whether you remember, when I was little kid, our teacher used to have that in hand to hit us when we don't do homework or when we do some noise in the class. Some of our students, when we were little kids, so our teacher used to have that. So Visfarita means it is longitudinally broken into pieces so that there is a right amount of uh, like exactly how much it has to hit the individual. So that measurement will be there. So that is why Visfarita. Visfarita is that Jarjara Vamshaha. It's to for Dandana. अभक्षिते इत्युक्ते अखादिते, अग्रे गच्छामः। तदेव दर्शयितुम् इष्टवान्। जर्जरवंशः इत्युक्ते किम् इति दर्शयितुम्। तेन सुप्तः अपि मम भयात् किं करोति एषः, सुप्तः अपि परिव्राजकः मम भयात् किं करोति, तत् जर्जरवंशेन, तेन इत्युक्ते जर्जरवंशेन भिक्षापात्रं ताडयति। अवगच्छन्ति भवन्तः? इत्युक्ते तत् जर्जरवंशं स्वीकृत्य मूषकं न पश्यति, यतोहि मूषकं न प्रकाशयति किल। कथम् उत्पतति, यदा निद्रा अन्तर्गतः भवति तदा एव उत्पतति। अतः सः किं करोति, मूषकभयात् भिक्षापात्रं ताडयति, जर्जरवंशेन भिक्षापात्रं ताडयति। अहमपि अभक्षिते, अहमपि अखादिते अभक्षिते अपि अन्ने, अन्नं तत् भवति, अभक्षिते अन्ने इत्युक्ते तत्र अन्नं भवति परन्तु अभक्षितं भवति मम, मयापि। अहमपि प्रहारभयात्, अहमपि किं करोमि, अपसर्पामि। यदा यदा सः जर्जरवंशेन भिक्षापात्रं ताडयति तदा तदा अहमपि प्रहारभयात् अपसर्पामि इत्युक्ते भिक्षापात्रात् दूरं गच्छामि। इदानीं स्पष्टमस्ति, एषः किं करोति, मूषकभयात् जर्जरवंशेन भिक्षापात्रं ताडयति। हिरण्यकः किं करोति, प्रहारभयात् भिक्षापात्रात् दूरं गच्छति। एवं युद्धं भवति अत्र, अपसर्पामि। परन्तु संस्कृतसारल्यं, विष्णुशर्मणः तत्र भावप्रकटनं, कवेः उपस्थापनम्, एतत् अतीव सौन्दर्यमस्ति अत्र अस्मिन्। अत एव पञ्चतन्त्रं बहु प्रसिद्धमस्ति। एवं तेन सह सकलां रात्रिं विग्रहपरस्य इत्युक्ते युद्ध, विग्रह इत्युक्ते युद्धं, कलहं, विग्रहपरस्य कालः व्रजति। एवं मम इत्युक्ते विग्रहपरस्य, तस्यापि तस्य कस्य, ताम्रचूडस्य, विग्रहपरस्य इत्युक्ते युद्धमेव मुख्यमिति रात्रिं, सकलां रात्रिं
विग्रहपरस्य कालः व्रजति एवं भवति। एवं तेन सह सकलां रात्रिं विग्रहपरस्य कालं व्रजति। अथ अन्यस्मिन् अहनि किञ्चित् भाष्यमपि वयं पश्यामः अत्र। प्रहारभयात् इत्युक्ते अभक्षिते अन्ने इत्युक्ते अखादिते अन्ने, प्रहारभयात् इत्युक्ते ताडनभयात्, अपसर्पामि इत्युक्ते दूरं गच्छामि, विग्रहपरस्य इत्युक्ते कलहायमानस्य तीर्थयात्राप्रसङ्गेन तद् अन्यत् अस्ति। अस्तु, अत्र गच्छामि। एवम् एवं तेन सह सकलां रात्रिं विग्रहपरस्य कालः व्रजति। अथ अन्यस्मिन् अहनि इत्युक्ते अन्यस्मिन् दिने तस्य मठे बृहत्स्फिक् नाम परिव्राजकः, तस्य सुहृत्, तस्य नाम किं? बृहत्स्फिक् इति तस्य नाम। बृहत्स्फिक् नाम परिव्राजकः, तस्य सुहृत् तीर्थयात्रा प्रसंगेन पान्तः इत्युक्ते मार्ग, पान्तः इत्युक्ते ट्रावेलर्। पान्तः प्रागुणिकः समायातः इति अस्ति। इत्युक्ते परिव्राजकः, तस्य नाम बृहत्स्फिक् इति अत्र अस्ति। तत्रापि पश्यन्तु भवन्तः। प्रागुणिकः इत्युक्ते किम्? प्रागुणिकः इत्युक्ते किम्? भवन्तः जानन्ति? अत्र द्रष्टुं शक्यते वा भवद्भिः? किम् अस्ति तत्र? अतिथिः। उत्तमं। केवलं भवतां सर्वेषां किञ्चित् नूतनं पदम् अस्ति, तत् निवेदयितुम् अहं पृष्टवान्। प्रागुणिकः इत्युक्ते अतिथिः समायातः। तं दृष्ट्वा प्रत्युत्थानविधिना संभाव्य प्रतिपत्तिः पूर्वकम् अभ्यागतक्रियया नियोजितः। इदानीं यदा अतिथि आगच्छति, तीर्थयात्रा प्रसंगेन पान्तः प्रागुणिकः अतिथिः समायातः, तं दृष्ट्वा किं करोति? आदरणपूर्वकं प्रत्युत्थानविधिना उत्थाय संभाव्य आदरणपूर्वेण प्रतिपत्तिः भवति किल, प्रतिपत्तिपूर्वकम् इत्युक्ते आदरणपूर्वकं तत्सर्वं कथं सेवां करोमि इत्यादि पूर्वकम् अभ्यागतक्रियया, क्रिया इति भवति, तेन नियोजितः भवति। अत्रापि पश्यन्तु, भाष्यमध्ये अपि भवतां सर्वेषां स्पष्टं भवति। प्रत्युत्थानविधिना इत्युक्ते उत्थानादिविधिना, संभाव्य इत्युक्ते सत्कारं, संभाव्य इत्युक्ते सत्कृत्य, प्रतिपत्तिपूर्वकम् इत्युक्ते विशेषात् विशेष आदरपूर्वकं, तदेव प्रतिपत्तिपूर्वकं, विशेष आदरपूर्वकम्। अभ्यागतक्रियया इत्युक्ते अतिथिक्रिया, अभ्यागत इत्युक्ते अतिथिक्रियया। कुशसंस्तरे इत्युक्ते मैट भवति किल, you spread that mat for a seat, right? कुशसंस्तरे, tat kusha, you know how the mats are made when they were little, all those mats were rolled, they're all made with kusha, that grass, special grass you put together, right? So that usual things that you know that you was missing all that now. Anyway, so अस्तु, अग्रे गच्छामः। नियोजितः, प्रतिपत्तिपूर्वकम् अभ्यागतक्रिया नियोजितः। ततश्च रात्रौ एकत्र कुशसंस्तरे द्वौ अपि प्रसुप्तौ। पूर्वकाले तथैव भवति किल, मित्रम् आगच्छति चेत् कुशसंस्तरे द्वौ अपि प्रसुप्तौ धर्मकथां कथयितुम् आरब्धौ। उभौ अपि किं कथयितुम् आरब्धौ। अथ बृहस्पतिः
कथा कथागोष्ठीषु कथागोष्ठीषु स ताम्रचूडः मूषकत्रासार्थं मूषकत्रासार्थम् इत्युक्ते भयं जनयितुं किं करोति? व्याक्षिप्तमनाः व्याक्षिप्तमनाः इत्युक्ते कदा मूषक आगच्छति इति भयात् जर्जरवंशेन इत्युक्ते तत् दण्डेन तेन दण्डेन किं करोति? भिक्षापात्रं ताडयन् तस्य शून्यं प्रतिवचनं प्रयच्छति। अत्र भवन्तः पश्यन्तु, गोष्ठी इत्युक्ते वार्तालापं। मित्राणां गोष्ठी कथं भवति? पुनः धर्म अधर्म इत नीति अनीति गुण दोष इत्यादि ज्ञानविशेष वार्तालापं भवति किल? तत्सर्वं मित्रालापं गोष्ठी एव भवति। अस्माकमपि इदानीं गोष्ठी एव अस्ति। वयं सर्वे अत्र मिलित्वा पञ्चतन्त्रम् अधिकृत्य कथागोष्ठी मध्ये वयं स्मः इदानीं। तादृशसमये यदि मित्रं किञ्चित् वदति चेत् वयम् आकाशं पश्यामः, शून्यं पश्यामः, अवधानं न दद्मः चेत् तत्र किं भवति? आदरणं न भवति किल, निरादरणं भवति किल, किञ्चित् अपमानमेव भवति किल। तत् सर्वम् इदानीं नीतिशास्त्रे अग्रे वदति, वक्ष्यति सः विष्णुशर्मा, कथं तथा न कर्तव्यम् इति एकं श्लोकं वदति अत्र। तद् बहु सम्यक् अस्ति। पुनः कथा मध्ये अपि कथं विष्णुशर्मा अस्मान् बोधयति अपि आश्चर्यम् अत्र तत्। पश्यतु, अत्र एकत्र भिक्षापात्रं ताडयन् मूषकत्रासार्थं, मूषकं कथम् अपसारयामि, कथं त्रासार्थं भयार्थं कथम् इति। परन्तु तस्मिन् समये यस्मिन् समये बृहस्पति गोष्ठीषु ताम्रचूडः यदा मूषकत्रासार्थं व्याक्षिप्तमनाः जर्जरवंशेन ताम्रचूडः कथं भवति? अवधानं ददाति वा? यदा यदा बृहस्पति वार्तालापं करोति तदा तदा अवधानं ददाति वा? व्याक्षिप्तमनाः भवति वा? व्याक्षिप्तमनः एव भवति, क्षिप्तमनः एव भवति किल। किमर्थं? कदा मूषकः अत्र आगच्छति इत्येव भयमस्ति तस्य। अतः किं करोति? जर्जरवंशेन भिक्षापात्रं ताडयन् भवति। तस्य प्रतिवचनं वदति वा? यदा यदा बृहस्पति मित्रं वदति प्रतिवचनं, परन्तु शून्यं प्रतिवचनं प्रयच्छति। शृणोमि, वदतु वदतु, इति वदतु। तत्र कीदृशं भवति तत्सर्वं वयं चिन्तयितुं शक्नुमः। अत एव विष्णुशर्मणः अत्र वैशिष्ट्यमस्ति, तन्मयः न किञ्चित् उदाहरति। तन्मयः इत्युक्ते तत्रैव कथं रक्षणं करोमि भिक्षापात्रम् इत्येव तन्मयः तस्य। न किञ्चित् उदाहरति, कदाचित् शून्यम् एवमेव तूष्णीं भवति कदाचित् इति। मित्रालापं समये, गोष्ठीसमये अतिथि आगत्य तथा वदति चेत् नीतिशास्त्रे तथा न कर्तव्यम् इति बोधयति इदानीम् अस्मान् एषः विष्णुशर्मा ग्रन्थकर्ता। अतः असौ अभ्यागतः इत्युक्ते अतिथिः, एषः अतिथिः। अथ असौ इत्युक्ते एषः, अभ्यागतः अथ एषः अतिथिः परं कोपम् उपागतः। आगच्छति कोपम्, अवमानमित्र भवति, तत्र कोपम् आगच्छति।
परं कोपम् उपागतः तमुवाच, तमुवाच इत्युक्ते ताम्रचूडमुवाच, भोः ताम्रचूड इति वदति कोपेन, भोः ताम्रचूड परिज्ञातः त्वं सम्यक् न सुहृत्, सम्यक् न सुहृत्, सम्यक् न परिज्ञातः त्वम् इति वदति। तेन मया सह साह्लादं न जल्पसि। इदानीं भवान् किमर्थं मया सह आह्लादेन न जल्पसि इत्युक्ते तत्र कारणमस्ति, त्वं सम्यक् मम आदरणं न करोति, यदि करोति तर्हि परिज्ञातः भवति किल त्वम्, अतः मया सह सा आह्लादेन सह न जल्पसि। तत् रात्रौ अपि त्वदीयं मठम्, इदानीं रात्रिः अस्ति, रात्रिः सञ्जाता, रात्रौ अपि एतत् त्वदीयं मठं, मठः अस्ति स्थानं, निवासस्थानं, त्वदीयं मठं त्यक्त्वा अहम् अन्यत्र मठे गमिष्यामि, यास्यामि इति कोपेन वदति। इदानीम् अहम् अत्र इतः निर्गच्छामि इति वदति। तद् रात्रौ अपि त्वदीयं मठं त्यक्त्वा अन्यत्र मठे यास्यामि इति वदति। तेन मया सह साह्लादं न जल्पसि इति कारणात्, तस्मात् कारणात् अहम् इदानीं रात्रौ अपि त्वदीयं मठं त्यक्त्वा अन्यत्र मठे यास्यामि। उक्तं च किमर्थं चेत् यदा यदा अतिथिः आगच्छति तदा तदा सत्कारं कथं भवति चेत्, एहि एहि आगच्छ आगच्छ, स्वागतं स्वागतं, समाश्रय, आसनमिदं, कस्मात् चिरात् दृष्टोऽसि, एतादृशवचनं भवति किल अतिथि आगच्छति चेत्। का वार्ता, अति दुर्बलोऽसि, कुशलं वा, प्रीतः, मम प्रीतः असि भवान् त्वम् इति, प्रीतोऽस्मि तव दर्शनात्, तव दर्शनात् अहं प्रीतः अस्मि इति अपि एवमेवं वक्तव्यम् अस्ति अतिथि आगमनसमये। एहि एहि आगच्छ, समाश्रय, आसनमिदम् इत्युक्ते प्रीतिवचनम्। एवं भवति, भवान् एतत् करोति, बहु सम्यक् अस्ति अग्रे, परन्तु समयः अतीतः इदानीम्, अनुवर्तयामः अग्रिमसप्ताहे। अस्तु, मङ्गलेन समापनम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरि ओम्, नमो नमः, धन्यवादः, शुभदिनं। महोदय आगामि वासरे शिकागो मध्ये मिलामः किं महोदय, शिबिरे? आम् आमामाम् आम् किल, अस्तु तर्हि अनन्तरं मिलिष्यामः तर्हि, इत्युक्ते